लक्ष्मी मे जागृतः पातु कमला पातु पृष्ठतः नारायणी शीर्षादेशे सर्वाङ्गे श्रीस्वरूपिणी रामपत्नीतो प्रत्यङ्गे रामेश्वरी सदावतु विशालाक्षी योगमया कौमारी चक्रनीतथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा अरिप्रिया अरिरामा जयङ्करी महोदरी कृष्णपारायणादेवी श्रीकृष्णमनमोहिनी जयङ्करी महारौत्री सिद्धिदात्री शुभङ्करी सुखदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमुञ्चतु कवचं तर्महा पुण्यं या पठेत भक्ति संयुतः त्रिसन्ध्या मीकसं्यं वा मुच्यते सर्वसंकटात् कवचस्यस्य पठनं धनपुत्र विवर्धनं भीतीविनाशणं चैव त्रिशूललोकेषु कीर्तितं बूर्जापत्रे सुमलिक्या रोचना कुङ्कुमेन तु धारणाद्गलादेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रं धनर्ति लभते धनं मोक्षर्ति मोक्षपाप्नुति कवचस्य प्रसादतः गर्भिणी लभति पुत्रं वन्द्याच्च गर्भिणी भवत् दारायेद्यति कण्ठे च तव वामाभौके यः पटे नियातो भक्त्यस्य एव विष्णुवद् भोवे तस्य नास्ति किञ्चिन्मयीतले पठित्वा पाटयित्वापि श्रुणुया च सर्वपापविमुक्तस्तु विमुग्धस्तु लभते परमा गतिं सङ्कटे विपदे घोरे तथा च राजाद्वारे च नौकायां तथा च रणमद्यथा पठनाधारणादस्य जयमाप्नोति निश्चितम् अपुत्र च तथा वन्द्या त्रिपक्षं शृणुयास्यति सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं श्रृणयद्यः शुद्धबुद्ध्य द्वौ मासौ विप्रवक्त्रः सर्वाङ्कमानवाप्नोति सर्वबन्धद्विमुच्यते मृतुवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगा विमुच्यता पटना सामध्यता लिखिवा पूजापत्रे अथवा ताड़पत्र के स्थापनीयतम गेहे नाग्निचौर भयम क्वचि शृणुयाधारेद्वापी पटे पाठिए यहाँ पुमा तस्मीनं प्रसन्नः सर्वदेवतः बहुना किमि होक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिः सदालक्ष्मीर् भक्तान् अनुग्रहकारिणी धारके पाटके चैव निश्चला निवसेत् भृवाम् इति श्रीलक्ष्मीकवच श्रीपद्मा कवचं नारायण उवाचुबिपेन्द्र पद्मयः शुभम् पद्मनाभेन यद्दतं ब्रह्मणे नापि पद्मके सम्प्राप्य कवचं ब्रह्म तत्पद्मे ससृजे जगत् पद्मालयाप्रसादेन स लक्ष्मिको बभुवासहा पद्मालया वरं प्राप्य पद्माश्च जगतां प्रभुः पद्मेण पद्मकल्पे च कवचं परमाद्भुतं दत्तं सनत्कुमाराय प्रियपुत्राय धीमते कुमारेण च यद्दत्तम् पुष्कराक्षाय नारद यद्धृत्वा पटनं ब्रह्म सर्वसिद्धेश्वरो महान्पत् स मन्वितः यद्धृत्वा च धनाध्यक्षः कुबेरश्च धनादीपः स्वयं भो पतिः सद्योह्य बवद्धारणाद्यतः कवचस्य प्रसादीन स्वयं दक्षप्रजापतिः धर्मश्च कर्मणां साक्षी पातायस्य प्रसादतः यद्रुत्वा दक्षिणे बाहु विष्णुः क्षीरोदाशितः भक्त्या विदते कण्डे च शेषो नारायणं अंशका यद्रुत्वा वामनं लेभे कश्यपश्चा प्रजापतिः सर्वदेवादिपहा श्रीमान् महेन्द्रो धारणाद्यतः राजा मृत्युः भगवान् बवधारणार्द्यतः त्रैलोक्यादि

शेशु विनियोगः प्रकृतिता पुण्यबीजम् छा महातम कवचम् परमात्मदम् होम ह्रीम कमलावसन्ये स्वाहा मे पातु मस्तकम् श्रीमे पातु कमलम् छा लोचने श्री श्री ॐ श्रीं क्लीं महालक्ष्म्ये स्वाहा मे पातु नासिका ॐ श्रीं पद्मालयायै च स्वाहा दन्तान् सदावतु ॐ श्रीं कृष्णप्रियाये च दन्तारन्ध्रं सदा ममास्कन्दं सदावतु ॐ श्रीं पद्मनिवासिन्ये स्वाहा नाभिं सदावतु ॐ ह्रीं श्रीं संसारमात्रे मम वृक्षः सदावतु ॐ श्रीं ॐ कृष्णकान्ताय स्वाहा पृष्ठं सदावतु ॐ सर्वाङ्गं मे सदावतु प्राच्यां पातु महालक्ष्मी कमलालय कमलालया मां दक्षिणे पातु नैरुत्यां श्रीहरिप्रिया पद्मालया पश्चिमे मां वायुव्यं पातु सा स्वयं उत्तरे कमला पातु चैशान्यं सिन्धुकन्यका नारायण

यत्पुलं लबते धर्मी कवचेन ततोदिकम् गुरुमाभ्यच्च विदिवत्कवचम् दाराहेतुय कण्ठी वा दक्षिणे बाहौस श्रीमन् प्रतिजन्मनि अस्ति लक्ष्मी गृहे तस्य निश्चला शतपुरुषम् देवेन्द्रश्च सुरेन्द्रश्च सोवद्यो निश्चितं भवेत् सा सर्वपुण्यवान् धीमान् सर्वयज्ञेषु दीक्षितः सा स्नातः सर्वतीर्थेषु यस्येदं गले यस्मै कस्मै न दातव्यं लोभामोहाभयैरपि गुरुभक्ता इदं ज्ञात्मा जपे लक्ष्मीं जगत्प्रसूं कोटिसङ्ख्यं प्रजात्नो विना मन्त्रः सिद्धिदायकः इति श्रीब्रह्मवैवर्ते महापुराणे तृतीये गणपतिखण्डे अष्टात्रिंशतमोऽध्याये नारदनारायणसंवादे श्रीलक्ष्मीकवचम् ॐ श्रीमहालक्ष्मी नमः